नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं नाट्यशास्त्रस्य नवमभागस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। रौद्ररसः कस्मात् उत्पद्यते? युद्ध प्रहार घात छेदन विदारण एतेभ्यः सर्वेभ्यः संभ्रमेभ्यः रौद्ररसः उत्पद्यते। रौद्ररसस्य अभिनयः कैः क्रियते? नानाशस्त्र प्रहरणेन शरीरं भुजकर्तनम् इत्यादिषु कार्येषु एतस्य रौद्ररसस्य अभिनयः क्रियते। यथा नानाशस्त्र प्रहरण संकुल शीरकबंध भुजकर्तनश्चैव एभिश्चार्थ विशेषै रस्याभिनयः प्रयोक्तव्यः। रौद्ररसे काः काः रौद्रात्मक क्रियाः जायन्ते? वागंगचेष्टादयः अपि रौद्रात्मकाः भवन्ति। तथा च अत्र प्रबल शस्त्र प्रहाराः समस्त क्रियाः अपि उग्रात्मकाः जायन्ते। वीररसस्य स्थायी भावः कः? उत्साहः। उत्साह कस्य रसस्य स्थायी भावः भवति? वीररसस्य। वीररसे कीदृशः प्रकृतिपुरुषः आलम्बनः भवति? उत्तम प्रकृतिकपुरुषः आलम्बनः भवति। केषां विभावानां संयोगात् वीररसः उत्पद्यते? असम्मोह अध्यवसाय न्याय विनयः अत्यधिक पराक्रमः शक्तिः प्रतापः प्रभावः एतेभ्यः सर्वेभ्यः विभावानां संयोगात् वीररसः उत्पद्यते। वीररसस्य अनुभावाः के भवन्ति? स्थैर्यं शौर्यं त्यागः विषादता इत्यादयः अनुभावाः भवन्ति। कैः अनुभावैः वीररसः प्रयुज्यते? स्थैर्यं शौर्यं त्यागः विषादता इत्यादि अनुभावानां अभिनयेन च वीररसः प्रयुज्यते। वीररसस्य संचारी भावाः के भवन्ति? धृतिः मतिः गर्वः वैरः ओग्रः अमर्षः रोमाञ्चादयः वीररसस्य संचारी भावाः भवन्ति। वीररसस्य भावरसः केभ्यः संभवति? उत्साह अध्यवसाय विषादशून्यता अविस्मयता सम्मोहशून्यता इत्यादिभ्यः विषयेभ्यः वीररसस्य भावरसाः संभवन्ति। वीररसस्य अभिनयः कैः क्रियते? स्मृतिः धैर्यं शौर्यं उत्साह पराक्रमः प्रभावः आक्षेपादीनां वाक्यानां प्रयोगं कृत्वा वीररसस्य अभिनयः अपि क्रियते। यथा स्मृतिर्धैर्य वीर्य शौर्योत्साह पराक्रम
प्रभावैश्च वाक्यैश्चाक्षेप कृतैर्वीररसाः सम्यगभिनय्याः भयानकरसस्य स्थायी भावाः कः भयम् भयम् कस्य रसस्य स्थायी भावाः भवति भयानकरसस्य अद्य एतावत् पर्यन्तं नवोभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः दशमभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।